श्री कृष्ण त्रैलोक्य नाम विजय कवचम चैंट और लिसन टू दिस फॉर विक्टरी एंड सक्सेस कृष्ण त्रैलोक्य विजय नाम कवचम नारद उवाच भगवन् श्रोतुमिच्छामि किं मन्त्रं भगवान् हर कृपया दात् परशुरामाय स्तोत्रं च वर्म च को वास्य मन्त्रस्याराध्य किं फलं कवचस्य च स्तनवनस्य फलं किं वा तद्भवान् वक्तुमर्हसि नारायण उवाच मन्त्राराध्यो हि भगवान् परिपूर्णतमः स्वयं गोलोकनाथ श्रीकृष्णो गोपगोपीश्वरप्रभो त्रैलोक्यविजयं नाम कवचं परमाद्भुतं स्तवराजं महापुण्यं भूतियोगसमुद्भवं मन्त्रं कल्पतरुं नाम सर्वकामफलप्रदम् ददौ परशुरामाय रत्नपर्वतसन्निधौ स्वयं प्रभानदीतीरे पारिजातवनान्तरे आश्रमे लोकदेवस्य माधवस्य च सन्निधौ महादेव उवाच वत्सा गच्छ महाभाग भृगुवंशसमुद्भव पुत्राधिकोऽसि प्रेम्णा मे कवचग्रहणं कुरु शृणु राम प्रवक्ष्यामि ब्रह्माण्डे परमाद्भुतं त्रैलोक्यविजयं नाम श्रीकृष्णस्य जयावहं श्रीकृष्णेन पुरा दत्तं गोलोके राधिकाश्रमे रासमण्डलमध्ये च मह्यं वृन्दावने वने अधिगुह्यतरं तत्त्वं सर्वमन्त्रौघविग्रहं पुण्यात् पुण्यतरं चैव परं स्नेहात् भवदामि ते यद्धृत्वा पटनादेवी मूलप्रकृतिरीश्वरी शुभं निशुभं महिषं रक्तबीजं जघानः यद्धृत्वाहं च जगतां संहर्ता सर्वतत्त्ववित् अवध्यं त्रिपुरं पूर्वं दुरन्तमपि लीलया यद्धृत्वा पटनाद्ब्रह्मा ससृजे सृष्टिमुत्तमा यद्धृत्वा भगवान् शेषो विधत्ते विश्वमेव च यद्धृत्वा कूर्मराजश्च शेषं धत्ते हि लीलया यद्धृत्वा भगवान् वायो विश्वाधारो विभुः स्वयं यद्धृत्वा वरुणस्सित्त कुबेरश्च धनेश्वर यद्धृत्वा पटनादिन्द्रो देवानामधिपः स्वयं यद्धृत्वा भाति भुवने तेजो राशि स्वयं रवि यद्धृत्वा पटनाच्छन्द्रो महाबलपराक्रम अगस्त्यः सागरान् सप्त यद्धृत्वा पटनात् पपौ चकार तेजसा जीर्णं दैत्यं वातापि सम्यकं यद्धृत्वा पटनाद्देवी सर्वाधारा वसुन्धरा यद्धृत्वा पटनात् पूता गङ्गा भुवन पावनी यद्धृत्वा जगतां साक्षी धर्मो धर्मभृतां वर सर्वविद्यादिदेवी सा यच्च धृत्वा सरस्वती यद्धृत्वा जगतां लक्ष्मी रन्नदात्री परात्परा यद्धृत्वा पटनाद्वेदान् सावित्री सा शुषाव च वेदाश्च धर्मवक्तारो यद्धृत्वा पटनाद्भृगो यद्धृत्वा पटनाच्छुद्धस्तेजस्वी हव्यवाहन सनत्कुमारो भगवान् यद्धृत्वा ज्ञानिनां वर दातव्यं कृष्णभक्ताय साधवे च महात्मने शठाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात् त्रैलोकविजयस्यास्य कवचस्य प्रजापतिं ऋषिश्चन्दश्च गायत्री देवो रासेश्वरः स्वयं
त्रैलोक्य विजय प्राप्तो विनियोग प्रकीर्तित परात्परं च कवचं त्रिषु लोकेषु दुर्लभम् प्रणवो मे शिरः पातु श्रीकृष्णाय नमः सदा पायात् कपालं कृष्णाय स्वाहा पञ्चाक्षरस्मृत कृष्णेति पातु नेत्रे च कृष्णस्वाहेति तारकम् हरये नम इत्येवं भ्रूलतां पातु मे सदा ॐ गोविन्दाय स्वाहेति नासिकां पातु सन्ततम् गोपालाय कमो गण्डो पातु मे सर्वतः सदा ॐ नमो गोपाङ्गनेशाय कर्णो पातु सदा मम ॐ कृष्णाय नमः शाश्वत पातु मेधरयुग्मकम् ॐ गोविन्दाय स्वाहेति दन्तौघं मे सदावतु पातु कृष्णाय दन्तादो दन्तोर्ध्वं क्लीं सदावतु ॐ श्रीकृष्णाय स्वाहेति जिह्विकां पातु मे सदा रासेश्वराय स्वाहेति तालुकं पातु मे सदा राधिकेशाय स्वाहेति कण्ठं पातु सदा मम नमो गोपाङ्गनेशाय वक्षः पातु सदा मम ॐ गोपेशाय स्वाहेति स्कन्धं पातु सदा मम नमः किशोरवेशाय स्वाहा पृष्ठं सदावतु उदरं पातु मे नित्यं मुकुन्दाय नमः सदा ॐ ह्रीं क्लीं कृष्णाय स्वाहेति करो पातु सदा मम ॐ विष्णवे नमो बाहुयुग्मं पातु सदा मम ॐ ह्रीं भगवते स्वाहानखं पातु मे सदा ॐ नमो नारायणायेति नखरन्ध्रं सदावतु ॐ ह्रीं ह्रीं पद्मनाभाय नाभिं पातु सदा मम ॐ सर्वेशाय स्वाहेति कङ्कालं पातु मे सदा ॐ गोपीरमणाय स्वाहानितम्बं पातु मे सदा ॐ गोपीरमणनाथाय पादौ पातु सदा मम ॐ ह्रीं क्लीं ऋषिकेशाय स्वाहा सर्वं सदावतु ॐ केशवाय स्वाहेति मम केशा सदावतु नमः कृष्णाय स्वाहेति ब्रह्मरन्ध्रं सदावतु ॐ माधवाय स्वाहेति मे लोमानि सदावतु ॐ ह्रीं श्रीं ऋषिकेशाय स्वाहा सर्वं सदावतु परिपूर्णतम कृष्ण प्राच्या मां सर्वधावतु स्वयं गोलोकनाथो मामग्नेयां दिशि रक्षतु पूर्णब्रह्मस्वरूपश्च दक्षिणे मां सदावतु नैत्रित्यां पातु मां कृष्ण पश्चिमे पातु मां हरी गोविन्द पातु मां शश्वद्वायव्यां दिशि नित्यशम् उत्तरे मां सदा पातु रसिकानां शिरोमणि ऐशान्यां मां सदा पातु वृन्दावनविहारकृत् वृन्दावनी प्राणनाथ पातु माध्वदेशत सदैव माधव पातु बलिहारी महाबल जले स्थले चान्तरिक्षे नृसिंह पातु मां सदा स्वप्ने जागरणे शश्वत् पातु मां माधव सदा सर्वान्तरात्मा निर्लिप्त पातु मां सर्वतो विभो इति ते कथितं वत्स सर्वमन्त्रौघ विग्रहं त्रैलोक्यविजयं नाम कवचं परमाद्भुतं मया श्रुतं कृष्णवक्त्रात् प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्य विधिवत् कवचं धारयेत्यः कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशय स च भक्तो वसेध्यत्र लक्ष्मीर्वाणि वसेत्तथ यदि स्यात् सिद्धकवचो जीवन्मुक्तो भवेत्तु स निश्चितं कोटिवर्षाणां पूजाया फलमाप्नुयात्
राजसूय सहस्राणि वाजपेय शतानि च अश्वमेधायुतान्येव नरमेधायुतानि च महादानानि यान्येव प्रादक्षिण्यं भुवस्तथा त्रैलोक्यविजयस्यास्य कलां नार्हन्ति षोडशी व्रतोपवासनियमं स्वाध्यायाध्ययनं तप स्नानं च सर्वतीर्थेषु नास्यार्हन्ति कलामपि सिद्धत्वमरत्वं च दासत्वं श्रीहरेरपि यदि स्यात् सिद्धकवचं सर्वं प्राप्नोति निश्चितं स भवेत् सिद्धकवचो दशलक्षं जपेत्तु य यो भवेत् सिद्धकवचः सर्वज्ञः स भवेत् ध्रुवम् इदं कवचमज्ञात्वा भजेत् कृष्णं सुमन्दधे कोटिकल्पं प्रजप्तोऽपि न मन्त्रः सिद्धिदायक ग्रहीत्वा कवचं वत्स महीं निक्षत्रियं कुरु त्रिसप्त कृत्वो निःशङ्क सदानन्दो हि लीनया राज्यं देयं शिरोदेयं प्रणादेयाश्च पुत्रक एवं भूतं च कवचं च देयं प्राणसङ्कटे श्री कृष्ण त्रैलोक्य विजयनाम कवचम् ओं नमो भगवते वासुदेवाय श्री गुरुभ्यो नमः।